अस्तु ध्येयमन्त्रं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं। वन्दे संस्कृतमातरं। पुटसंख्या 1600 116 तत्र अभ्यासः अस्ति। दशमपाठस्य षष्ठः अध्याय अभ्यासः। पंचमबिन्दौ एतत् संख्याकेषु गीताश्लोकेषु उपयुक्तानि तरप् तमप्रत्ययान्तानि अथवा ईयसुन् इष्ठन् प्रत्ययान्तरूपाणि च अन्विष्यत इति आसीत्। तदाधारेण अग्रे अभ्यासाः सन्ति। इदानीं दशमपाठस्य षष्ठः अभ्यासः। उचितैः तरप् तमप्रत्ययान्तैः ईयसुन् इष्ठन् प्रत्ययान्तैः वा रिक्तस्थलानि पूरयत। प्रथमं वाक्यं यद्यत् आचरति इतरः जनः तत्तदेव आचरति। सः यत् प्रमाणं कुरुते लोकः तत् अनुवर्तते। तृतीयाध्यायस्य 21 श्लोकः। किं भवति अत्र रिक्तस्थानं? श्रेष्ठः यद्यत् महोदय। श्रेष्ठः यत् यत् आचरति इतरः जनः तत्तदेव आचरति। अहिताः तव सामर्थ्यं निन्दन्तः बहून् अवाच्यवादान् वदिष्यन्ति। ततः किम् अस्ति? अत्र रिक्तस्थानं किं भवति? दुःखतरं महोदय। उपरि अपि अभ्यासे अस्ति महोदय, तत् दत्तमस्ति महोदय। कृपया सर्वेपि आन् कृत्वा उत्तराणि वदन्तु। तृतीयं वाक्यं तृतीयोऽध्यायस्य 35 श्लोकः। स्वधर्मे निधनं डैश् रिक्तस्थानं परधर्मः भयावहः। अत्र रिक्तस्थानस्य उत्तरं किं? स्वधर्मे निधनं श्रेयः। स्वधर्मे निधनं श्रेयः परधर्मः भयावहः। अत्र श्रेयः इति कस्मिन् लिङ्गे अस्ति? पुंलिङ्गे अस्ति महोदय। न, नपुंसकलिङ्गे। पुंलिङ्गे किं रूपं भवति श्रेयः इत्यस्य? श्रेयान् इति पुंलिङ्गे। स्त्रीलिङ्गे श्रेयसी इति। श्रेयः इति सकारान्त नपुंसकलिङ्गशब्दः। श्रेयस् इति प्रातिपदिकं। श्रेयः श्रेयसी श्रेयांसि। अत्र निधनम् इत्यस्य विशेषणं। स्वधर्मे निधनं श्रेयः इति पदम्। चतुर्थं वाक्यम् अथवा धीमतां योगिनां कुले जन्म भवति। ईदृशं जन्म लोके दुर्लभतरं महोदय। दुर्लभतरम् इति भवति। विभिन्नजन्मानि भवन्ति। तेषु जन्मसु एतादृशं जन्म दुर्लभतरम् इति। पञ्चमं वाक्यं मत्तः डैश् किञ्चित् अन्यत् नास्ति। उत्तरं परतरं। मत्तः परतरम्। अत्र स्थानम् इति अर्थं स्वीकुर्वन्तु। इदं सर्वं सूत्रे मणिगणाः एव मयि प्रोतम्। अत्र मत्तः परतरम् उचितं स्थानं नास्ति इति भावः। अतः परतरम् इति नपुंसकलिङ्गे प्रयुक्तमस्ति। अत्र परब्रह्मस्वरूपम् इत्यर्थे वा स्थानम् इत्यर्थे वा तत्र नपुंसकलिङ्गे प्रयोगः कृतः। षष्ठः अभ्यासः त्वं
चराचरस्य अस्य लोकस्य पिता असि पूज्यः डैश गुरुः असि गरीयान् पूज्यः गरीयान् गुरुः असि गरीयान् इति कस्मिन् लिङ्गे अस्ति पुंलिङ्गे पुल्लिङ्गे अस्ति तस्य स्त्रीलिङ्गे किं रूपं भवति गरीयसि गरीयसी दीर्घः गरीयसि नपुंसकलिङ्गे गरीयः गरीयः इति भवति समीचीनम् उत्तमम् एवमेव अग्रे सप्तम अभ्यासः अस्ति अधः गीताश्लोकानां संख्या दत्ता अस्ति तान् श्लोकान् भवन्तः उच्चैः पठन्तु तत्रापि तरप् तमप् अथवा इयसुन् इष्ठन् इष्ठन् इति प्रत्ययान्तपदानि सन्ति जनार्दन बुद्धिः कर्मणः डैश इति ते मतमस्ति जायसि जयसि मतमस्ति चेत् घोरे कर्मणि मां किमर्थं नियोजयसि इदानीं वदन्तु जायसि जायसि इति कस्मिन् लिङ्गे अस्ति स्त्रीलिङ्गे अस्ति पुंलिङ्गे अस्ति तर्हि महोदय कस्य विशेषणं बुद्धिः समीचीनं बुद्धेः विशेषणम् इत्यस्य विशेषणं बुद्धिः स्त्रीलिङ्गशब्दः मतिः बुद्धिः स्त्रीलिङ्गशब्दाः सन्ति बुद्धिः जायसी अथवा श्रेष्ठा अस्ति इत्यर्थः त्वं नियतं कर्म कुरु कर्म अकर्मणः अपेक्षया डैश ज्यायः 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 अत्र कर्मशब्दस्य विशेषणं नपुंसकलिङ्गे अकर्मणः अपेक्षया పనిని వదిలిపెట్టడం కన్నా పని ఆచరించడము మిన్న ఇత్యర్థే కర్మ అకర్మణః అపేక్షయా జ్యాయః తే శరీరయాత్ర అకర్మణः న ప్రసిద్ధ్యేత్ इति श्लोकः तृतीयं वाक्यं स्वानुष्ठितात् परधर्मात् विगुणः स्वधर्मः श्रेयान् पञ्चत्रिंशत्तमवाक्यं श्लोकः पञ्चत्रिंशः श्लोकः तत्र श्रेयान् इति भवति स्वधर्मः श्रेयान् अस्ति इति। चतुर्थं वाक्यं तस्मात् मनुष्येषु कश्चित् मे प्रियकृत्तमः अत्र तमप्रत्ययः अस्ति सर्वेषु मनुष्येषु एकः प्रियकृत्तमः भवति तस्मात् अन्यः न भवति इति अस्ति महोदय प्रियकृत्तमः न प्रियकृत्तमः न तस्मात् अन्यः डैश रिक्तस्थानं किम् अन्यः प्रियतरः भुवि नास्ति न भविष्यति इति वाक्यं तस्मात् मनुष्येषु कश्चित् मे प्रियकृत्तमः तस्मात् अन्यः अत्र तरप्रत्ययः किमर्थमस्ति अत्र तस्मात् मनुष्यात् इति एकम् अपरः इति द्वाव्यवस्थः तस्मात् अपेक्षया द्वितीयः नास्ति अतः द्वयोः एव अत्र द्वयोः एकस्य अतिशयः अतः तरप्रत्ययः प्रथमवाक्ये तमप् अस्ति किमर्थं सर्वेषु मनुष्येषु इति अस्ति अतः तत्र तमप् अस्ति द्वितीयवाक्ये तरप्रत्ययः प्रियतरः इति वाक्यम् उत्तमम् पञ्चमं सर्वेभ्यः पापेभ्यः अपि असि चेत् सर्वं पापं ज्ञानप्लवेनैव सन्तरिष्यसि अत्र किं भवति रिक्तस्थानं पापकृत्तमः सर्वेभ्यः पापेभ्यः पापकृत्तमः अपि असि चेत् सर्वं पापं ज्ञानप्लवेनैव सन्तरिष्यसि अग्रे षष्ठं वाक्यं कृष्ण हे कृष्ण कर्मणां सन्न्यासं पुनः योगं च शंससि एतयोः यत् डैश तत् सुनिश्चितम् एकं मे ब्रूहि श्रेयः तत् सुनिश्चितम् कर्मसन्न्यासः
अनयोः श्रेष्ठतरः कः इति वाक्ये अत्र अनयोः श्रेयः कः इति श्रेयः इति निश्चित्य मां वदतु इति वाक्यमस्ति। एतत् सर्वं लिखन्तः सन्ति खलु सर्वेपि? आं महोदय। पेन्सिल् द्वारा वा लिखन्तु, अथवा तत् श्लोकं दृष्ट्वा पूर्वमेव लिखितवन्तः इतोपि उत्तमम्, अन्यथा पुनः द्रष्टुं बहु समयः गच्छेत्। अतः अभ्यासं पूर्वं लिखितवन्तः उत्तमं, न लिखितं चेत् इदानीं भवन्तः लिखन्तु। अग्रे सप्तमं वाक्यं, सर्वेषां योगिनामपि यः मद्गतेन अन्तरात्मना श्रद्धावान् मां भजते सः मे प्रियतमः। प्रियतमः सर्वेषाम् अपेक्षया इति अस्ति। युक्ततमः किं महोदय? युक्ततमः। युक्ततमः। अस्तु, श्लोकः कः कोऽपि पठितुं शक्नोति? मद्गतेन अन्तरात्मना श्रद्धावान् भजते यमां समे युक्ततमो मतः इति श्लोके अस्ति महोदय। समे युक्ततमो मतः, समे युक्ततमः मतः इति वाक्यं समीचीनम्। अष्टमं वाक्यं, विज्ञानसहितं डैश् रिक्तस्थानं ज्ञानं ते प्रवक्ष्यामि यत् ज्ञात्वा अशुभात् मोक्षसे। अत्र किं गुह्यतमं ज्ञानं महोदय। विज्ञानसहितं गुह्यतमं ज्ञानं ते प्रवक्ष्यामि, अत्यन्तं रहस्यमयम् इत्यपि इत्यर्थे। ये भक्ताः अष्टमवाक्यस्य रिक्तस्थानं लिखितवन्तः प्रायः गुह्यतमं ज्ञानम् इति उत्तरं। नवमं वाक्यं, ये भक्ताः एवं सततयुक्ताः त्वां पर्युपासते ते चापि अक्षरमव्यक्तं पर्युपासते तेषां के योगवित्तमाः। योगवित्तमाः। योगवित् इत्युक्ते कः अर्थः? योगं जानाति वेत्ति। धर्मवित् इत्युक्ते धर्मं वेत्ति, धर्मं जानाति इति धर्मवित्। ज्ञानवित् इत्युक्ते ज्ञानं जानाति इति ज्ञानवित्। एवमेव योगवित् इत्युक्ते वेदं जानाति इति वेदवित्। धर्मवित् धर्मं जानाति इति धर्मवित्। तेषु अतिशयः धर्मवित्तमः इत्यर्थे ये धर्मं जानन्ति तेषु अत्यन्तम् अतिशयार्थं बोधयितुं धर्मवित्तमः इति प्रयोगः। योगवित्तमः तमाः महोदय। तदेव बहुवचने, अहम् एकवचनम् उक्तवान्, तत् बहुवचने। ते सर्वेपि ये एतादृशम् अभ्यासं कुर्वन्ति, उपासनां कुर्वन्ति, ते सर्वेपि योगवित्तमाः। एकः चेत् योगवित्तमः। दशमं वाक्यम्, अव्यक्तचेतसां तेषां क्लेशः। उत्तरं किम्? अधिकतरः महोदय। अधिकतरः वा अधिकतमः वा? अव्यक्तचेतसां तेषां क्लेशः तरः महोदय। श्लोकम् एकः पठतु, श्लोकं सम्पूर्णं पूर्णतया। एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। समाप्तम्। अग्रे क्लेशोऽधिकतरस्तेषाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। अव्यक्तचेतसां तेषां पुरुषाणां क्लेशः अधिकतरः अस्ति। अधिकतरः इति वक्तुं शक्नुमः। सम्यक्, तत्र तरः एव इति शब्दः। महोदय अत्र तेषाम् इति अस्ति खलु, मह्यमपि एतत् सन्देहम् आगच्छति, कथं महोदय? तेषां जनानां सम्बन्धार्थे षष्ठी, न तु अतिशयार्थः। अत्र दुःखतरं, दुःखं सामान्यं दुःखं भवति, ततोपि विशिष्टं दुःखम् इत्यर्थे
दुःखतरम् अन्यत् किमपि न भवति इत्यर्थे एव अस्ति। सामान्यदुःखं विशिष्टं दुःखं तावदेव। अत्र बहवः जनाः सन्ति इति न, तेषां सर्वेषाम् अत्यन्तं दुःखं भवति इत्यर्थे दुःखतरं भवति इति वाक्यं। न तु ते सर्वेपि दुःखतराः इति न खलु। तरप् शब्दः एव उचितः। 11 वाक्यम्। अनघा इदं शास्त्रम् इति मया उक्तं। किमिति उक्तं? गुह्यतमं शास्त्रं। गुह्यतमं शास्त्रं। सर्वेषु शास्त्रेषु एतद् गुह्यतमम् इत्यर्थे गुह्यतमम् इति प्रयोगः। सर्वाणि शास्त्राणि सन्ति, बहुविधानि रहस्यमयानि सन्ति, एतद् अत्यन्तं रहस्यमयम् इत्यर्थे गुह्यतमम् इति प्रयोगः। एतद् बुद्ध्वा बुद्धिमान् कृतकृत्यश्च स्यात् इति वाक्यम्। इदं गुह्यतमं शास्त्रम् इति मया उक्तम् इति। अन्तिमं वाक्यम् अस्मिन् अभ्यासे। तस्मात् मनुष्येषु कश्चित् मे प्रियकृत्तमः। प्रियकृत्तमः। प्रियकृत् इत्युक्ते प्रियं करोति इति प्रियकृत्। तेषु अति प्रियकृत् भवति प्रियकृत्तमः। यथा वेदवित्तमः धर्मवित्तमः इति वयं पठितवान्, तथैव प्रियम् आचरति इत्यर्थे प्रियकृत् इति शब्दः। ये प्रियम् आचरन्ति बहवः सन्ति भक्ताः तस्य, तेषु सः अत्यन्तं प्रियतमः भवति इत्यर्थे प्रियकृत्तमः इति वाक्यम्। अस्तु, एतेषु 12 वाक्येषु कस्यापि सन्देहः स्यात् प्रष्टुं शक्नुवन्ति। भवतु। इदानीं जानीता तरप् तमप् प्रत्ययौ इव डतरच् डतमच् इत्यपि प्रत्ययौ स्तः। तयोः योजनेन कतर कतमा अन्यतर अन्यतमा इत्यादीनि शब्दरूपाणि सिद्ध्यन्ति। प्रत्ययौ डतरच् डतमच्, किन्तु एषः सर्वनामशब्देभ्यः भवति। किम् इति शब्दात् कतरः कतमः इति प्रत्ययः किमिति शब्दात् भवति। तद् अन्यशब्दात् अन्यतरः अन्यतमः इति पदद्वयम्। एवं 4 शब्दाः भवन्ति, किन्तु अत्र प्रत्ययः अस्ति डतरच् डतमच्। तरत् तमप् न इति ज्ञातव्यम्। अन्यतरः अन्यतमः इत्यत्रापि डतरच् इति एकः प्रत्ययः, डतमच् इति एकः प्रत्ययः। अवशिष्टं भवति तर तम इत्येव। किन्तु स्मर्तव्यं किम् इति शब्दात् डतरच् डतमच् प्रत्ययो भवतः, तदानीं कतरः कतमः। अन्यः अन्यौ अन्ये इति शब्दात् सोऽपि सर्वनामशब्दः। डतरच् डतमच् प्रत्ययो भवतः, तदानीम् अन्यतरः अन्यतमः। इदानीं द्वौ यथा वानरराजयोः वानरराजः कः? सुग्रीवः। वानरराजयोः अन्यतरः वाली अथवा अन्यतमः సుగ్రీవः ఒకడు ఇత్యర్థే. వారిలో ఒకడు ఇతను इत्येव वाक्यं भवति. इतोपि द्वितीयं वाक्यं सरलं वाक्यं रामस्य पुत्रयोः अन्यतरः लवः. रामस्य पुत्रयोः अन्यतरः लवः कुशः इति वाक्यं वक्तुम्. ఒకడు పుత్రులు ఇద్దరిలో ఒకడు इति वाक्यार्थः. तद् लवः अपि भवितुमर्हति, कुशः अपि भवितुमर्हति. एतदेव वाक्यं बहूनां मध्ये करणीयं चेत्
तरप्रत्यय डतरच् प्रत्ययः न भवति। यथा दशरथस्य पत्नीषु अन्यतमा कौसल्या, तर्हि कति सन्ति इति बहुवचने सन्ति इति भावः। अन्यतरः इति शब्दः प्रयुक्तः चेत् द्वौ इत्यर्थः। रामस्य दशरथस्य पुत्रेषु अन्यतरः लक्ष्मणः, भरतः, रामः, शत्रुघ्नः कोऽपि भवितुमर्हति। वकडु इत्यर्थे, वारिलो वकडु। यथा भारतस्य आक्रामकारिषु अन्यतरः अन्यतमः अस्ति कसब् इति वक्तुं शक्नुमः। आतङ्कवादिषु अन्यतमः कसब्। कारणं किं? बहवः आतङ्कवादिनः सन्ति। देशभक्तेषु अन्यतमः भगत्सिंहः इति वयं वक्तुं शक्नुमः। तथा अन्यतमः इत्युक्ते बहूनां मध्ये, अन्यतरः इत्युक्ते द्वयोः मध्ये इति। भावम् अवगतवन्तः? कतरत् शब्दस्यापि तथैव प्रयोगः, द्वयोः कतमः एन्नोवाडु इति अर्थः तेलुगु भाषायां वक्तव्यं चेत्। एन्नोवाडु इति द्वयोः मध्ये चेत् कतरः इति प्रयोक्तव्यम्, एन्नोवाडु इति बहूनां मध्ये प्रष्टव्यं कतमः प्रयोगः। यथा श्रीधरसुकुमारयोः कतमः बुद्धिमान्, यवरु एन्नोवाडु इति अर्थद्वयमपि आगच्छति। किम् इति शब्दः खलु प्रश्नवाचकः शब्दः, संख्यामपि पृच्छति अथवा प्रश्नमपि पृच्छति। श्रीधरसुकुमारयोः कतरः बुद्धिमान् इति वाक्ये श्रीधरसुकुमारयोः श्रीधरः बुद्धिमान् इति वाक्यं। रामभरतलक्ष्मणेषु कतमः ज्येष्ठः, यवरु इत्यपि अर्थः आगच्छति, वाक्यानुसारं सन्दर्भानुसारम् एन्नोवाडु इत्यपि आगच्छति। कतमः ज्येष्ठः इत्युक्ते रामः ज्येष्ठः इति वाक्यं भवितुमर्हति। कृष्णमहोदय वदतु। कतरत् शब्दस्य स्त्रीलिङ्गपदं किं भवति महोदय? आकारान्तशब्दः। तरप् तमपि यथा अस्ति तथैव रूपाणि। कतरः, कतरा, कतरम्, कतमः, कतमा, कतमम्, अन्यतरः, अन्यतरा, अन्यतमम्। कतरत् इत्युक्ते किं भवति महोदय? किं किं? कतरत्, कतरत् इति नास्ति, कतर इत्येव शब्दः। अतः एकः श्लोकः अस्ति महोदय, न चैतद् विद्मः कतरन्नो गरीयो इत्युक्ते कतरन्नो मीन्स् कतरत् प्लस् नः। एकवारं तिष्ठतु वदामि। कतरश्त् इति खलु? अधः एव अस्ति महोदय। न अधः अस्ति, भवतु, अर्थं पश्यन् अस्मि, अर्थं तत्र नास्ति खलु। कतरत् एकवारं कोशं पश्यन् अस्मि। कतरत् खलु? कतरन् नः అని వస్తుంది कतरन् सन्धिविच्छेदः। कतरत् न, कतरन्न इति वाक्यं भवति। तत्र कतरत् इति तकारः अस्ति, नपुंसकलिङ्गे कतरत् इति भवति वा इति एकवारं पश्यन् अस्मि। అక్కడ నముడాగమం కాదా మహోదయ? కతరన్నో గరియో దగ్గర तकारस्य नकारादेशः परसवर्णः। कतरत् नो इति विच्छेदः। एतदेकवारं वदामि महोदय, दृष्ट्वा अत्र नास्ति। अस्तु क्रमशः गच्छामः, तत्र पदविच्छेदं कृत्वा अहं पुनः सूचयिष्यामि। इदानीं तरप् तमप् प्रत्ययौ यथा भवतः तथैव एतस्यापि रूपाणि भवन्ति इति। हंसिके इदानीम् अग्रिमपुटमस्ति भगवद्गीता। तेषु अन्यतमं सूचयन्तु। बहुषु अत्र क्षम्यतां, कुत्र स्मः वयं?
श्रीधरसुकुमारयोः कतरः बुद्धिमान् तत्र द्वौ स्तः अतः श्रीधरः बुद्धिमान् डतरच् इति प्रत्ययः जातः रामभरतलक्ष्मणेषु कतमः ज्येष्ठः यवरु पेद्दवाडु इत्यर्थे रामः ज्येष्ठः अत्र डतमच् इति प्रत्ययः किमर्थमस्ति इत्युक्ते रामभरतलक्ष्मणाः त्रयः सन्ति अतः डतमच् इति प्रत्ययः अग्रे तयोः अन्यतरम् आह्वयतु वारिద్దరిలో ఒకడిని इति वाक्ये अन्यतरः इति प्रयोगः द्वयोः एकस्य इति तेषु अन्यतमम् आह्वयतु इत्युक्ते ते बहवः सन्ति तत्र कक्षायां तेषु अन्यतमम् एकम् आह्वयतु इति वक्तुं तत्र डतमच् इति प्रत्ययः प्रयुक्तः अस्ति एतावत्पर्यन्तं यद्वयं पठितवन्तः तत्र प्रश्नः अस्ति वा कस्यापि महोदय नमस्कार प्रसाद महोदय वदतु रामभरत लक्ष्मणेषु कथमः बुद्धिमान् यदि अस्ति तर्हि रामलक्ष्मणभरतेषु कः बुद्धिमान् इति दोषं वा पुनः वदतु रामलक्ष्मणभरतेषु कः बुद्धिमान् इति प्रश्नं कृतं चेत् तत् दोषयुक्तः भवति वा दोषः नास्ति एतेषु त्रयेषु भवान् यदि निश्चयार्थं पृच्छति तर्हि कः श्रेष्ठः कः ज्येष्ठः इति पृच्छति दोषः नास्ति किन्तु एतेषां भवान् अतिशयरूपेण वीरंदरिलो गొప్పవాడు ఎవరు వీరిలో గొప్పవాడు ఎవరు इत्यर्थे सामान्यार्थे कः श्रेष्ठः कः बुद्धिमान् इति दोषः नास्ति भवान् एतेषु तुलनां कृत्वा एतेषु अतिशयार्थं वीरंदरिलो कूडा चाला मिक्किलि तेलिवैनवाडु इति भवान् विशेषम् अतिशयार्थं वाक्यं बोधयितुम् इच्छति तत्र डतमचि प्रत्यये अपि दोषः नास्ति चिन्ता यथा सामान्यवाक्यं विशिष्टं वाक्यम् इति द्विधा भवति सामान्यवाक्यम् इत्युक्ते कक्षायां विद्यमानाः सर्वेपि उत्तमाः रामः बुद्धिमान् इति प्रत्ययः सामान्यवाक्यं सर्वेषु छात्रेषु बुद्धिमत्तरः रामः इति वाक्यं रामः बुद्धिमान् इति वाक्यं भावदृष्ट्या समानः अस्ति अर्थदृष्ट्या किन्तु मम भावः भिन्नः अस्ति एतेषाम् अपेक्षया अतिशया बुद्धिः तस्य अस्ति इति यदि बोधयितुम् इच्छामि तम प्रत्ययः वक्तव्यः सामान्यरूपेण बागा चदुताडु इति सामान्यार्थे चेत् बुद्धिमान् रामः बुद्धिमान् अस्ति कक्षायां रामः बुद्धिमान् अस्ति सर्वेषु छात्रेषु रामः बुद्धिमत्तरः इति अहं किं करोमि अतिशयार्थं बोधयितुं यत्र इच्छामि तत्र एतत् वाक्ये दोषः नास्ति धन्यवादः अन्यः कोऽपि प्रश्नः महोदय आम् यस्तनकक्षायां महोदय वयं इयसून् इष्टन् प्रत्ययं पठितवन्तः खलु महोदय तत्र किञ्चित् सन्दर्भं वर्तते महोदय अत्र इदानीं यत् पठितं तत् पृच्छतु प्रथमम् अन्यविषयम् अनन्तरं कक्षायाः अन्ते पृच्छामि अथवा कक्षायाः आदौ भवेत् इदानीं यत् चलति तस्मिन् विषये प्रश्नः अन्यः कोऽपि प्रश्नः अस्ति भवतु इदानीं न चेतद्विद्मः कतरोन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः ते अवस्थिताः प्रमुखे धार्तराष्ट्राः इति श्लोकः अस्ति अत्र डतरच् प्रत्ययान्तम् अन्विष्य लिखता इत्यत्र कतरत् नः गरीयः न च एतत् विद्मः वयम् एतत् न जानीमः किम् एतयोः द्वयोः अपि कः गरीयः किम् ఈ రెండిట్లో గొప్పదేది మేము గెలుస్తామా వారు గెలుస్తామా ఇది
తత్ర సహ ప్రశ్నం పృచ్చతి వారు మమ్మల్ని గెలిచినా మేము వారి గెలిచినా కూడా గెలుపు అనేది ఒకరి వైపు వస్తుంది ఎట్టి పరిస్థితుల్లో. తత్ర కిం శ్రేష్టం వయం జయం ప్రాప్నుమः వయం రాజ్యం ప్రాప్నుమः किन्तु ते सर्वेपि मृताः भविष्यन्ति. यदि ते जयं प्राप्नुवन्ति ते उत्तमः तेषां लाभः अस्ति तेषां जयः भवति, किन्तु अस्मकं पक्षे ये सन्ति ते सर्वेपि मृताः भविष्यन्ति. इदानीं जयपराजययोः किम् उचितं किं श्रेष्ठम् इति वयं न जानीमः, यतः यानेव हत्वा न जिजीविषामः. इदानीं दुर्योधनं भीष्मं द्रोणाचार्यम् इत्यादीन् हत्वा जयं प्राप्नुमः, किन्तु जीवितुमेव न शक्नुमः, यथा मम बान्धवाः सर्वे मृताः सन्ति. अस्माकं जनान् वयं मारयित्वा यत् जयं प्राप्नुमः तद् आनन्दाय न भवति इति तदेव वदति. यान् एव हत्वा न जिजीविषामः जीवितुं न इच्छामः ते अस्माकं पुरतः तिष्ठन्ति. के सर्वे धृतराष्ट्रपक्षिणः सर्वेपि द्रोणाचार्यः भीष्मः इत्यादयः सर्वेपि इति सः वदति. अत्र कतर इति शब्दे तरप्रत्ययः अस्ति. जयपराजययोः कः श्रेष्ठतरः इति वक्तुं न शक्नुमः इति. अत्र कतरत् इत्यत्र डतरत् प्रत्ययः, गरीयः इत्यत्र कः प्रत्ययः अस्ति? नपुंसकलिङ्गे कः प्रत्ययः? ईयसुन्. ईयसुन् प्रत्यय. इदानीं त्रिविधप्रत्ययाः सन्ति. तरप् तमप् स्पष्टमस्ति अस्माकं. द्वितीयः प्रत्ययः अस्ति ईयसुन् इष्ठन् जोडि अस्ति तद्द्वयम्. एतदपि सर्वत्र सामान्यशब्देभ्यः भवति, तरप् तमप् अपि भवति. तृतीयप्रकारक प्रत्ययो स्तः डतरत् डतरच् डतमच् इति प्रत्ययो. एतौ द्वौ सर्वनामशब्देभ्यः भवतः. यथा उदाहरणं किम् इति शब्दात् कतरः कतमः. एवमेव अन्यशब्दात् अन्यतरः अन्यतमः इति सर्वनामशब्देभ्यः एव भवन्ति. के डतरत् एवं डतरच् इति प्रत्ययाः. सम्यक् महोदय. प्रसाद महोदय वदतु. किं सर्वनामशब्दात् अतिरिच्य कोऽपि अन्यत्